मारुतिकविः विन्ध्याचलपारिराज्ययोः केचन ग्रामाः समुद्रतीरस्य समीपे आसन्। अतः ते ग्रामाः चण्डमारुतेन अधिकवायुना वा पुनः पुनः हानिम् अनुभवन्ति स्म। तान् ग्रामान् परितः विद्यमानेषु अरण्येषु कदाचित् दावानलः उत्पन्नः, ग्रामाः दग्धाः जाताः च। एतस्मात् कष्टात् ग्रामस्थाः यावत् मुक्ताः अभवन्, तावती काले अतिवृष्टिरूपम् अन्यत् कष्टम् उपस्थितम् अभवत्। अतः ग्रामीणाः महतीं हानिम् अनुभूतवन्तः। ग्रामीणानाम् एतत् कष्टं दृष्ट्वा नितरां खिन्नः तत्प्रदेशीयः भूस्वामी अशोकवर्मा ग्रामीणानाम् एतत् कष्टं कथञ्चित् निवारणीयम्, इतः परं ग्रामे एतादृशी स्थितिः यथा न उत्पद्येत तथा किमपि करणीयम्। एतदर्थं महान् व्ययः करणीयः भवेत् कदाचित्। भवतु नाम इति निश्चित्य ग्रामप्रमुखाणां गोष्ठीम् आयोज्य विषयम् उपस्थापितवान्। तस्मिन् समये तत्र उपस्थितः ज्योतिषिकः भूस्वामिनम् उक्तवान्, प्रभो, प्रकृतेः विरुद्धं वयं किमपि कर्तुं न शक्नुमः। भूमिः, जलं, वायुः, अग्निः, आकाशः च पञ्चभूतानि सन्ति। अस्माकं देशे अपि एतानि सन्ति एव। वायुकुमारः हनुमान् अस्माकं रक्षकः अस्ति। तस्य स्मरणार्थम् एकस्य विग्रहस्य प्रतिष्ठापनं कृतं चेत् अस्माकं हितं भवेत्। हनुमान् अस्मान् रक्षेत् इति। भूस्वामी ज्योतिषिकस्य अभिप्रायम् अङ्गीकृतवान्। सः अनुक्षणम् एव हनुमतः विग्रहप्रतिष्ठापनार्थम् उत्तमं स्थलं चितवान्। तत्र फलवृक्षान्, पुष्पसस्यानि च वर्धयित्वा सुन्दरम् उद्यानं करणीयम् इति आदिष्टवान्। अल्पे एव काले तत् स्थलं सुन्दरोद्यानरूपेण परिवृत्तं जातम्। तत्र जनानाम् आकर्षणार्थं वृक्षसम्पत्तिभिः सह उत्साहः अपि निर्मिताः आसन्। प्रकृतेः प्रकोपस्य निवारणार्थं तस्मिन् वने हनुमतः विग्रहस्य प्रतिष्ठापनम् अपि प्रवृत्तम्। तस्मिन् स्थले एव एकस्य मन्दिरस्य निर्माणम् अपि कारितवान् भूस्वामी। मन्दिरस्य उद्घाटनदिने भूस्वामिना सह ग्रामस्थाः सर्वे तत्र आगताः। सुन्दरे तस्मिन् वने हनुमन्तम् उद्दिश्य स्वरचितानि पद्यानि उक्तवन्तः केचन कवयः, केचन हनुमतः भजनं कृतवन्तः। अनन्तरं भूस्वामी जनान् उक्तवान्, एकस्मिन् दिने सुन्दरकाण्डस्य पारायणं वयं सर्वे मिलित्वा करिष्यामः। अतः भवन्तः सर्वे अधिकसंख्यया रामायणपुस्तकं स्वीकृत्य आगच्छन्तु इति। तस्मिन् समये कश्चित् उच्चैः रोदनं कुर्वन्, भवितव्यं भवेत् एव, देवः रुष्टः दुष्टः च अस्ति। सुन्दरकाण्डपठनेन हनुमान् सन्तुष्टः न भवति। अहं रामायणस्य सुन्दरकाण्डं पद्यरूपेण रचितवान् अस्मि। तथापि एतेषु दिनेषु आगतायां महत्यां वृष्ट्यां तत् सर्वं नष्टं जातम् इति उच्चस्वरेण आक्रन्दनं कृतवान्। तदा भूस्वामी तं स्वसमीपम् आहूय, प्रकृतिः पञ्चभूतैः निर्मिता अस्ति। तेषु पञ्चभूतेषु अन्यतमस्य जलस्य कोपः कथञ्चित् आगतः। तस्य कारणतः न केवलं भवान्, अपि तु समग्रः ग्रामः एव हानिम् अन्वभवत्। अतः गतस्य विषये अलं चिन्तया भवान् पुनः सुन्दरकाण्डं लिखतु। तदर्थम् अहं धनव्यवस्थां करिष्यामि। पञ्चभूतेषु अन्यतमः सः वायुपुत्रः यथा सर्वेभ्यः सन्तोषं दद्यात्
तथा तत्र तस्य श्लाघनं कृत्वा पद्यानि लिखतु इति उक्तवान्। भूस्वामिनः एतत् वचनं श्रुत्वा सः कविः लज्जाम् अनुभवन्, स्वामिन्, अहं कश्चन कविः इत्येव विस्मृतवान् आसम्। मया रामायणं सुन्दरकाण्डान्तं यावत् लिखितम् आसीत् अपि। अतिवृष्टिकारणतः मम समग्रः प्रयत्नः व्यर्थः जातः इत्यतः अहं विवेकहीनः सन् भगवन्तं निन्दितवान्। नष्टस्य पुनर्लेखनं शक्यते इत्येव विस्मृतवान् आसीत् मया। मां क्षाम्यतु कृपया। भवता निर्मितम् एतत् वनं मधुवनं भवेत्। पञ्चभूतेषु अन्यतमात् चतुर्भूतात् जन्म प्राप्तवान् आकृतिविशेषः पञ्चम द्वितीयभूतयोर्मध्ये स्थितं दूरं क्रान्त्वा प्रथमभूतसन्तानं धैर्यम् उक्त्वा तृतीयभूतस्य स्नेहं सम्पाद्य कोलाहलं सृष्ट्वा पुनः पञ्चमद्वितीयभूतयोर्मध्ये स्थितं दूरं क्रान्त्वा प्रथमभूतसन्तानस्य सन्तोषं जनयित्वा अस्मिन् मधुवने उपस्थाय भवतां शुभं करोतु इति उक्तवान्। तस्य वचनं श्रुत्वा आस्थानकविः उत्थाय, अहो, भवतः पद्यम् अपूर्वमस्ति। भवान् अत्र अस्ति इति कारणतः अस्माकम् अपि गौरवं वर्धते। पञ्चमभूतानां द्वारा सुन्दरकाण्डं भवान् परिचायितवान्। भवतः वाक्चातुर्यं श्लाघनीयम् एव इति उक्तवान्। अनन्तरं सः कविः जनान् उद्दिश्य पद्यस्य भावार्थम् उक्तवान्। पञ्चमभूतेषु भूमिः प्रथमा, द्वितीयं जलं, तृतीयः अग्निः, चतुर्थः वायुः, पञ्चमः आकाशः च अस्ति। चतुर्थभूतस्य वायोः पुत्रः हनुमान् द्वितीयपञ्चमभूतयोर्मध्ये, तन्नाम समुद्रजलाकाशयोर्मध्ये उड्डयनं कुर्वन् लङ्कां प्राप्तवान्। प्रथमभूतसन्तानभूतां भूम्याः पुत्रीं सीतां समाश्वस्य तृतीयभूतस्य अग्नेः साहाय्येन सः लङ्कादहनं कृतवान्। अनन्तरं पुनः समुद्राकाशयोर्मध्ये डयमानः सीतायाः सन्तोषं जनयन् वालिना निर्मितं मधुवनम् आगतवान्। सः हनुमान् भवतां शुभं करोतु इति एतस्य कवेः आशयः। एषः सुन्दराकाण्डं चातुर्येण निरूपितवान् अस्ति इति उक्तवान्। एतत् श्रुत्वा सर्वे करताडनं कृतवन्तः। भूस्वामी तस्य जनस्य समीपं गत्वा, महाकवे, सः मारुतिः एव भवतः मुखात् सुन्दराकाण्डस्य वर्णनं कारयित्वा पुनः सुन्दराकाण्डं लिखतु इति आज्ञापितवान् अस्ति। राज्यं राजानः च कदाचित् नश्येयुः नाम, किन्तु कविकृतिः चिरस्थायिनी भवति। अद्यारभ्य भवन्तं मारुतिकविः इत्येव आह्वयामः। भवान् सुन्दराकाण्डं रचयित्वा अस्माकम् अपि कीर्तिं वर्धयतु इति उक्तम्। कथा समाप्ता।